अन्धकारनिवहं विनिहन्तुमीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेश शिशिरीकृति जागरूकान् एकाम्रनाथ तरुणी करुणावलोकान्। मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि। आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणाम् तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानाम्। कल्लोलितेन करुणारसवेलितेन कल्माषितेन कमनीय मृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन। साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डव चमूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः। अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशम् कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते। ताटङ्कमौक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्वशुभपादपमस्मदीयम् कामाक्षि तावककटाक्षमतङ्गजेन्द्रः। छायाभरेण जगतां परितापहारे ताटङ्गरत्नमणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन्मकरन्दजालम् कामाक्षि राजति कटाक्षसुरद्रुमस्ते। सूर्याश्रयप्रणयिनी मणिकुण्डलांशुलौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहराननकान्तिसिन्धुं कामाक्षि राजति कटाक्षकलिन्दकन्या। प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोरिदमैकमत्यम्। यान्ति सदैव मरुतामनुकूलभावम् भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमये तपनात्मजेव गङ्गाधरोरसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलेव कामाक्षि राजति कटाक्षरुचिच्चटाते। संस्कारतः किमपि कन्दलितान् रसज्ञकेदारसीम्नि सुधियामुपभोगयोग्यान्। कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेकः। चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिपथाक्रमजागरूकः। कैवल्यमेव किमु कल्पयते न तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः। सञ्जीवने जननि च्यूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संसम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते। नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन् नराणाम्। वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः। कामद्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चल दृगञ्चलमेखलाते। आश्चर्यमम्ब भजतां झटिति स्वकीय सम्पर्क एव विधुनोति समस्तबन्धान्। कुण्ठीकरोतु विपदं मम कुञ्चितभ्रूचापाञ्चितश्रितविदेह भवानुरागः। रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः। श्रीकामकोटि शिवलोचन शोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसाद्रमचिरात् प्रचुरेण शङ्गे। केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा। पीयूषवर्षशिशिरा स्फुटदुत्पलश्रीमैत्रीनि सर्गमधुरा कृततारकाप्तिः कामाक्षि संश्रुतवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवति त्वदपाङ्गमाला। अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिव अञ्चितकण्टकावम् भृङ्गेव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिस्त्वदपाङ्गमाला। केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमणि छविदीपशोभे शङ्गे कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभेदे। अत्यन्त शीतलमतन्द्रयतु क्षणार्धं मस्तोकविभ्रममनङ्गविलासकन्दम्। अल्प। अल्पस्मिताधृतमपार कृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयि कामकोटि मन्दाक्षरागतरलीकृति पारतन्त्र्यात् कामाक्षि मन्तरतराम् त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशालि चक्षुः आनन्दमेति मुहुरर्घशशाकमौलेः। त्र्यम्बकं त्रिपुरसुन्दरि हर्म्य भूमिः अङ्गं विहार सरसि करुणा प्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षणभूभृतस्ते। वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहम् रूपम् त्रिलोकनयनामृतमम्ब तेषाम् कामाक्षि येषु तव वीक्षणपारतन्त्री। माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितराणि मग्नम् जालेन शृङ्गलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ। उन्मत्य बोधकमलाकरमम्ब जाड्यस्तम्भे रमम् मम मनोविपिने भ्रमन्तम् कुण्ठी कुरुष्व तरसा कुटिलाग्रसीमा कामाक्षि तावककटाक्षमहाकुशेन उद्वेलितस्तबकितैः ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रह केसरीन्द्रः। स्नेहार्द्रतां विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः। मानोधतो मकरकेतुरसौधुनीते कामाक्षि तावककटाक्षकृपाणवल्ली श्रौतीं व्रजन्नपि सदा सरणिं मुनीनाम् कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निज समीप निवासलोलम् प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तवकितस्मितफेनराशौ कामाक्षि वक्त्ररुचि सञ्चयवारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मी आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितमेदुर तारकान्ति ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा च कोरैः कालाञ्जनं च तव देवि निरीक्षणं च। कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगदीषु पूर्वम् अन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतन पावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिनाङ्कमौलेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिः स्वयं वरणमार्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि कुरु प्रसादसाहायकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमुं ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम्। कामाक्षि सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्त चित्रम् कामाक्षि काश्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनञ्जनता च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशुस्थोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचे कदम्बम् उद्यानमम्ब करुणाहरिणे क्षणायाः कामाक्षि तावककटाक्ष महेन्द्र नीलसिंहासनं श्रुतवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातक्षणं सपयमा तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्तरभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्तस्मितांशुकृतभस्मविलेपनेन कामाक्षि कुण्डलमणि द्युतिभिर्चटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलित विभ्रमशङ्कराय आलोकनाय तव भक्त शिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य। लोलालकालिकृततोरणमाल्यशोभे कामेश्वरि प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः। मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव क्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां कलरुचा शशिशेखरस्य कामाक्षि कान्ति सरसीं त्वदपादलक्ष्मीः मन्दं समाश्रयति मज्जनकेलनाय। काषायमं शुकमिव प्रकटं दधानो माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावक कटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमाप्रतस्ते कामाक्षि शून्यमुपमानम् अपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च कोष्ठप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लिवीचि सुभगे मुखकान्ति सिन्धौ कामाक्षि वारिभरपूरणलम्बमान कालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैर्धवलिता मणिकुण्डलांशु सम्पर्कलोहितरुचिः त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारस निर्झराम्भः सम्पर्कपक्ष्मलरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वा कदम्बकविडम्बनमातनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचेस्तमसां निरोधा दोषानुषङ्गजडतां जगतां धुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमस्वरोहः प्रत्यङ्मुखं तु नयनं। स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम्। कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेषगताभिमानम् आगत्य तत्परिसरं श्रवणावतं स व्याजेन नूनमभयार्तनं मातनोति। आश्चर्यमम्ब मदनाभ्युदयावलम्बः कामाक्षि चञ्चल निरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोस्तदेव विपरीततया मुनीनां जन्तो सकृत् प्रणमतो जगदीड्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षि माक्षिकज्जरीमिव वैखरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयतेन जलानुषङ्गम् भृङ्गावली किमुररी कुरुते न पद्मम् किं वा कलिन्दतनया सहतेन भङ्गम् कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावकतृणीहरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितमम्ब मोहकन्दोत्कृतं भवमयं विषपादपं मे तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थदेशिककटाक्षभिषक्प्रसादात् तत्रापि देवि लभते सुकृते कदाचित् अन्यस्य दुर्लभमपाङ्गमहौषधं ते कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तो लब्ध्वा सुखं समधियो विचरन्ति लोके साकूतसंलपितसम्भृतमुग्धहासं व्रीडानुरागसहचारि विलोकनं ते कामाक्षि कामपरिपन्थिनि मारवीरसाम्राज्य विभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लिचापकुटिली कृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुखलाभमपाङ्गवीरः कामाकुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददातु कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनाम्। कलहायते ते। कामाक्षि कालि मम देन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः। कामाक्षि मन्मथरिपुं प्रतिमारतापमोहान्धकार जलदागमनेन नृत्यन् दुष्कर्म कञ्जुकिकुलं कबलीकरोतु। व्यामिश्रमे च करुचिस्त्वदपाङ्गकेके कामाक्षि मन्मथरिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपादम्। प्रेमागमो दिवसवत्विकजीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति। मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदश राजति किं पचानः। कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचक्षणं ते। नीलालकामधुकरन्ति मनोज्ञनासामुक्तारुचः प्रकटकन्दभिसाङ्कुरन्ति। कारुण्यमम्ब मकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते। आकाङ्क्ष्यमाण फलदान विचक्षणायाः कामाक्षि तावक कटाक्षक कामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाशबन्धाः स्फुटं तनुभृतः पशुतां त्यजन्ति। संसारधर्म परितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति। प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावक कटाक्ष निरीक्षणानि सन्धुक्षयन्ति मुहुरिन्धनराशिरीत्या मारद्रुहो मनसि मन्मथ चित्रभानुम्। कालाञ्जन प्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावम् काञ्ची विहाररसिके कलुषार्तिचोरम् कल्लोलयस्व मयि ते करुणाकटाक्षम्। क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रातेन मां जननि काञ्चीपुरी विभूषे। कामाक्षि केऽपि सुजनास्त्वदपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोरकुटुम्बपोषाः नक्तं दिवप्रसवभूनयना भवन्ति। नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलदेः कलशीसुतेन पाशत्रया त्वयममी परिमोचनीयाः। अत्यन्त चञ्चलमकृत्रिम। गरिममञ्जनं किं झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुर किमु हुताशन सङ्गहीनः कामाक्षि नेत्ररुचि नीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्तिबीजाय विभ्रममदोदय घूर्णिताय कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणां निन्दाङ्कुरो विदलितोत्पलचातुरीणां दीपाङ्कुरो भवतमिस्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः। कैवल्य दिव्यमणिरोहण पर्वतेभ्यः कारुण्य निर्झय पयः कृतमज्जनेभ्यः कामाक्षि किङ्करित शङ्कर मानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षण विभ्रमेभ्यः। अल्पीय एव नवमुत्पलमम्बहीना मीनस्य वासरणिरम्बुरुहां च किं वा दूरे मृगे दृगसमञ्जसमञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः। मिश्रे भवद्भसित पङ्किल शङ्करोरसीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूत ललितश्रवणोत्पलोऽसौ कामाक्षि बालैव राजति ते कटाक्षः। प्रौढीकरोति विदुषां नवसूक्तिघाटे चूताटवीषु बुधकोकिललाल्यमानम् माध्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षण विलास वसन्तलक्ष्मीः। कूलं कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहम् तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीम् कामाक्षि किं तव कटाक्षमहाम्बुवाहः। जागर्ति देवि करुणाशुकसुन्दरी ते ताडङ्गरत्नरुचिदाडिमखण्डशोणे कामाक्षि निर्भरकटाक्षमरीचिपुञ्जमाहेन्द्र नीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिमसौ तव दृष्टिपातः। किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत्। एषा तवाक्षि सुषमा विषमायुधस्य नाराजवर्षलहरी नगराजकन्ये शङ्के करोति शतधा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः। बाणेन पुष्पधनुषः परिकल्प्यमाणत्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम्। मारद्रुहामुकुटसीमनिलाल्यमाने मन्दाकिनी पयसि ते कुटिलं चरिष्णुः कामाक्षि कोपरभसाद् वलमानमेन सन्देहमङ्कुरयति क्षणमक्षिपातः। कामाक्षि संवलितमौक्तिककुण्डलांशु चञ्चत्सितश्रवणचामरचातुरीकः स्तम्भे निरन्तरम् अपाङ्गमये भवत्या बद्धश्च कास्तिमकरध्वज मत्तहस्ती। यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावत् चिरान्नमता नराणाम् आविर्भवत्यमृतदीधिति बिम्बमम्ब संविन्मयं हृदयपूर्वगिरीन्द्रशृङ्गे। कामाक्षि कल्पविटपीव भवत्कटाक्षो दित्सुः समस्तविभवं नमतां नराणाम् भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम्। अत्यन्त शीतलम् अनर्कल कर्म पाककाकोलहारि सुलभम् सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षि नीलमिदमित्ययमेव भेदः। अज्ञातभक्तिरसमप्रसरद्विवेकम् अत्यन्त गर्वमनधीत समस्तशास्त्रम् अप्राप्त सत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः। पातेन लोचनरुचेस्तव कामकोटि पोतेन पातकपयोधि भयातुराणाम् पूतेन तेन नवकाञ्चन कुण्डलांशुवीतेन शीतलय भूधरावलीम्।